ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः प्रपन्नः पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दन पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवैरणनदि कैवर्तककेशवा पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा संबोधना बोधितम्। लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसिन श्रेयसे। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसः पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगण देवाय तस्मै नमः। वयम् अधुना नवम अध्याये दशम श्लोकपर्यन्तं वयं पठितवन्तः। अधुना 11 श्लोकः पठनीयः अस्ति। तत्र अस्माभिः पूर्वमेव चिन्तितमासीत्
एतत् विशिष्य एषः अध्यायः कीदृशः अध्यायः अस्ति इत्युक्ते किञ्चित् कठिनम् इति वक्तुं न शक्नुमः तत्सर्वम् आपेक्षिकमस्ति खलु कठिनं सरलम् इति पदस्य प्रयोगः अर्थदृष्ट्या यदा वयं चिन्तयामः तस्मिन् सन्दर्भे शुद्ध वेदान्तरीत्या अत्र चिन्तनं चलति तस्मात् श्लोकस्य आन्तरङ्गिकम् अर्थं वयम् अवगच्छामः चेत् पठनसन्दर्भे अनुभूतिः वयं प्राप्तुं शक्नुमः अनुभूतिः इत्युक्ते अनुभूय वयं पठितुं शक्नुमः प्रत्येकं श्लोकं यदा वयं पठामः विशिष्य भगवद्गीता सदृश ग्रन्थानाम् अध्ययन सन्दर्भे आध्यात्मिक ग्रन्थानाम् अध्ययन सन्दर्भे स्वजीवने तस्य अनुभूतिः भवति चेत् किञ्चित् वा अनुभवः भवति चेत् पठनस्य स्वारस्यम् अपि भविष्यति जीवने प्रतिक्षणम् अपि तेन प्रयोजनमपि वयं द्रष्टुं शक्नुमः तस्मात् अस्माकं जीवनेन सह प्रत्येकं श्लोकस्य अपि अर्थचिन्तनम् अस्माभिः करणीयम् अधुना दशम श्लोकपर्यन्तं वयं दृष्टवन्तः 11 श्लोकः अस्ति पश्यतु संस्कृतभाषायां प्रथमः द्वितीयः तृतीयः चतुर्थः पञ्चमः षष्ठमः इति प्रयोगः नास्ति षष्ठः सप्तमः अष्टमः नवमः दशमः इत्युक्ते 10th अध्यायः दशमः अध्यायः तत्र एकः मकारः अस्ति किन्तु 11 अध्यायः 11 श्लोकः इति वदति 11 इति वदति चेत् 11th इत्यर्थः संख्या केवलं वदति चेत् कथं वक्तव्यम् 11 12 13 एवमेव उपविंशतिपर्यन्तं 90 पर्यन्तम् एवमेव गच्छति किञ्चित् संस्कृतस्यापि अध्ययनम् एतेन सह भवतु इति कारणेन संख्याविषये उक्तवान् भवन्तः जानन्ति एव पूर्वमेव तदापि संस्कृतस्य प्रयोगसन्दर्भे अस्माभिः तस्मिन् विषये किञ्चित् चिन्तनीयं कारणं बहूनां कथनसमये 11तमः अथवा 11मः इति सर्वं श्रूयते अत्र तादृशं नास्ति 11 इति वदति चेत् विसर्गसहित उच्चारणं वयं कुर्मः चेत् तस्य अर्थः कः 11th श्लोकः 11 श्लोकः अधुना वयं 11 श्लोकः पठामः 11 श्लोकः अस्ति इदानीम् अस्माकं पुरतः तं श्लोकं वयं पठामः 11 श्लोकं वयं पठामः प्रथमं श्रवण संस्कारेण पारायणं कथं कर्तुं शक्नुमः अथवा श्लोकं सम्यक् पठितुं शक्नुमः इति सोपानं प्रति वयं सञ्चरामः
अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम् परं भावमजानन्तो मम भूतमहेश्वरम्. पुनः अपि स्पष्टतया वयं शृणुमः. अवजानन्ति अवजानन्ति नास्ति. अवजानन्ति मां मूढा. अवजानन्ति मां मूढा मानुषीं षकारं मानुषीं तनुमाश्रितम्. आश्रितं नास्ति, आश्रितं. पुनः अपि श्लोकं पश्यन्तु. अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्. मया सह सर्वेपि उच्चैः पठन्तु. अवजानन्ति मां मूढा. एकैकः अपि स्वयं उच्चैः उक्त्वा स्वस्य उच्चारणं शृणोतु. भवन्तः शृण्वन्ति चेदेव भवन्तः अवगच्छन्ति स्वस्य उच्चारणे कुत्र दोषाः सन्ति इति, कुत्र परिष्करणीयाः अंशाः सन्ति इति. बहूनां कुत्र दोषः भवति तादृशानाम् उल्लेखनम् अत्र मया क्रियते. किन्तु भवद्भिः स्वयं द्रष्टव्यं मम कुत्र स्वाभाविकतया दोषः भवति तत् स्पष्टं कर्तुं भवन्तः प्रयत्नं कुर्वन्तु. अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्. अग्रिमपङ्क्तिं पठामि. परं भावमजानन्तो. अजानन्दो नास्ति, अजानन्तो इति अस्ति तकारं. परं भावमजानन्तो मम भूतमहेश्वरम्. मम भूतमहेश्वरम्. परं भावमजानन्तो मम भूतमहेश्वरम्. सर्वे मिलित्वा वयं श्लोकं पठामः. अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्. परं भावमजानन्तो मम भूतमहेश्वरम्. अग्रे गच्छामः. पदच्छेदः करणीयः. सरलमस्ति, विशेषेण किमपि अत्र नास्ति. अवजानन्ति प्रथमपदमस्ति. मां मूढा मानुषीं तनुम् आश्रितां. पश्यतु, तनुम् आश्रितां, तनुम् आश्रितां. परं परमित्येव अस्ति. भावमजानन्तो, सरलमेव, भावम् अजानन्तः, भावम् अजानन्तः मम भूतमहेश्वरम्. कानि पदानि सन्ति? अवजानन्ति मां मूढा मानुषीं तनुम् आश्रितां परं भावम् अजानन्तः मम भूतमहेश्वरम्. प्रत्येकं पदस्य अर्थचिन्तनं कुर्मः. अवजानन्ति इत्युक्ते परिभवन्ति इत्यर्थः. अवजानन्ति अवगच्छन्ति अथवा एवं चिन्तयन्ति. पश्यतु, तत्र तस्मिन् पदे माम् अवजानन्ति, मां ते एवं परिचयं कुर्वन्ति इत्यर्थः. मम परिचयं भगवान् वदति, मम परिचयं ते कथं कुर्वन्ति, मां ते कथम् अवगच्छन्ति, मां ते कथं परिचिनन्ति.
अवजानन्ति माम् अवजानन्ति मां ते अवगच्छन्ति के मूढा अविवेकिनः इत्यर्थः येषां विवेकः नास्ति ते मां कथम् अवगच्छन्ति मानुषीं तनुम् आश्रिताम् ते मां कथम् अवगच्छन्ति मानुषीं मानवीं मनुष्यः इव तनुम् इत्युक्ते मूर्ति अथवा शरीरम् आश्रितां प्राप्तं ते मां कथम् अवगच्छन्ति के मूढाः इत्युक्ते सामान्यतया ये ब्रह्मज्ञानं न प्राप्तवन्तः ये ज्ञानिनः न सन्ति ये पंडिताः न सन्ति ते मां कथम् अवगच्छन्ति अहम् एक मूर्तिः अस्मि इति ते अवगच्छन्ति अहम् एकः मनुष्यस्वरूपी अस्मि इति ते अवगच्छन्ति अस्माकं सर्वेषां कार्यम् एव भगवान् वदति वयं भगवन्तं कथम् अवगच्छामः अस्मत्सदृशः एकः मनुष्यः इति वयम् अवगच्छामः किल तस्य शरीरस्य केशादिपादवर्णनं वयं कुर्मः तस्य कृते नैवेद्यं समर्पयामः अनन्तरं यदा अस्माकं सामान्यविकाराणां प्रकटनं तस्य पुरतः गत्वा कुर्मः मम स्तरः इत्युक्ते मम स्थितिः कुत्र अस्ति तत्र स्थित्वा एव अहं भगवन्तम् अवगच्छामि परम् इत्युक्ते श्रेष्ठम् अन्तिमम् इत्यर्थः परं भावं परं तत्त्वं यथार्थतत्त्वम् अथवा अन्तिम तत्त्वम् अथवा परमश्रेष्ठभावः अजानन्तः न अवगच्छन्ति ते न अवगमनं विना अनवगच्छन्तः इत्युक्ते अवगमनं विना मम भूतमहेश्वरं मम भूतानाम् अधिपतिम् इत्युक्ते सर्वविध प्रपञ्चे विद्यमान सर्वेषाम् अधिपतिः अस्ति कः भगवान् इत्युक्ते ईश्वरः तादृशं मां ते कीदृशम् अवगच्छन्ति अहम् एकः मनुष्यः इति ते चिन्तयन्ति अत्र अर्जुनस्य समीपं वदति इति कारणेन इतोपि स्पष्टतया भगवान् बोधयति अहं वसुदेवपुत्रः इति सः चिन्तयति वसुदेवपुत्रः कृष्णः मम बन्धुः कृष्णः इत्येव सः माम् अवगच्छति तद् महाभारतस्य वातावरणे महाभारतस्य पश्चात्तलं विचिन्त्य कथायाः आधारेण वयं चिन्तयामः चेत् उत्तम अवगमनमस्ति किन्तु अस्माकं समीपे भगवान् किं वदति वयम् इत्युक्ते के एकैकः अस्मासु एकैकः भगवन्तं कथं पश्यन्ति इत्येव अत्रत्य विषयः अस्ति वयं कथं भगवन्तम् अवगच्छामः अस्माकम् अन्तरङ्गे आत्मज्ञानं नास्ति चेत् आत्मज्ञानम् इत्युक्ते अहं कः इति अहं न जानामि चेत् मम स्वत्वस्य मम अवगमनं सम्यक् नास्ति चेत् अग्रिमश्लोकेन सह एतस्य श्लोकस्य सम्बन्धः अस्ति तदा पूर्णतया अर्थावगमनं भवति स्वाभाविकतया वयं सर्वेपि रजोगुण तमोगुण सत्त्वगुण गुणत्रय विषये एव चिन्तनं चलति गुणत्रयाणां मेलनेन अस्माकं सृष्टिः जाता अस्मासु बहवः कस्मिन् स्तरे भवन्ति इति वदन्ति तमोगुणस्तरे अथवा रजोगुणस्तरे स्थित्वा
वयं तत्र भगवन्तं द्रष्टुं प्रयत्नं कुर्मः। तत्र स्थित्वा वयं यदा चिन्तयामः ततः कीदृशचिन्तनं बहिरागच्छति? मयि तमोगुणः एव अस्ति चेत् एतं प्रपञ्चम् अहं तमोगुणात्मकम् एव द्रष्टुं शक्नोमि। आलस्यं, जडत्वं, तमोगुणस्य गुणाः अस्माभिः चिन्तनीयाः। तस्मिन् स्तरे एव वयं जीवनं कुर्मः चेत्, वयं भवामः चेत्, वयं भगवन्तम् अथवा ज्ञानम् अथवा प्रकाशं यदस्ति तं तत्र बन्धनं कर्तुं, तस्य बन्धनं कर्तुं वयं प्रयत्नं कुर्मः। किन्तु साक्षात् भगवान् कः इत्येव अत्र चर्चा चलति। उत्तम उदाहरणेन वयं तस्य अवगमनं प्राप्तुं प्रयत्नं कुर्मः। पश्यतु, एकत्र यदा प्रकाशः भवति, वस्तुतया सः प्रकाशः एव भगवान्। इदानीं मां परितः बहूनि वस्तूनि सन्ति। मां परितः भवन्तः यत्र उपविशन्ति तत्र एव भवन्तः चिन्तयन्तु। भवन्तं परितः बहूनि वस्तूनि सन्ति। आसन्दः अस्ति, पुष्पाणि सन्ति, पुस्तकानि सन्ति, पात्राणि सन्ति, वस्त्राणि सन्ति, बहूनि वस्तूनि, कपाटिकाः सन्ति, किमपि भवतां परितः एतानि सर्वाणि वस्तूनि तत्र एव सन्ति। किन्तु यदा प्रकाशः भवति, एतानि सर्वाणि वस्तूनि स्वस्य रूपं तत्र प्रकाशयति। सत्यम्, आसन्तं दृष्ट्वा अहम् आसन्तम् इति अवगच्छामि। आसन्तम् इति वयमेव नाम दत्तवन्तः। तत् वस्तु आसन्तस्य प्रकाशनं करोति। मम पुरतः दूरवाणी अस्ति, दूरवाणी इति प्रकाशयति। पुस्तकम् अहं पुस्तकम् एव इति प्रकाशयति। भिन्न भिन्न वस्तूनि तस्य तस्य सत्त्वं ते प्रकाशयन्ति। एवं चेत् अत्र दूरवाणी इति यद् प्रकाशयति तद् वा भगवान्, अथवा पुस्तकम् इति प्रकाशयति तद् वा भगवान्? एकैक स्वरूपम्। अर्जुनः इति अस्ति, कृष्णः इति अस्ति, वसुदेवः इति अस्ति। अत्र पश्यतु, एकैक अस्माकं मध्ये गोपालन् महोदयः इति अस्ति, अभिजित् महोदयः इति अस्ति, पद्मकुमारः इति अस्ति, अथवा भिन्न भिन्न स्वरूपाणि सन्ति। एतादृश प्रकाशस्य अस्मान् सर्वान् अपि, अथवा भवन्तः यत्र उपविशन्ति तस्य प्रकोष्ठे, तस्मिन् प्रकोष्ठे विद्यमानानि सर्वाणि वस्तूनि एकैकं सत्त्वं ते प्रकाशयन्ति। भगवान् कः? अस्माकं चिन्तनमस्ति एतद् एकम् एकम् एकं यद् यद् प्रकाशयति तदस्ति भगवान्, तदस्ति भगवान्, तदस्ति कृष्णः अस्ति, शिवः अस्ति, गणेशः अस्ति, अथवा गोविन्दः अस्ति, रामः अस्ति। एतत् सर्वमपि अस्माकं सङ्कल्पः एव। वस्तुतया कः भगवान्? एतेषां सर्वेषाम्, इदानीम् उदाहरणरूपेण एव वदन्नस्मि, भवतां प्रकोष्ठे विद्यमानानां वस्तूनां दर्शनं कदा भवतां भवति? तस्मिन् प्रकोष्ठे यदा प्रकाशः भवति तस्मिन् समये भवति खलु? सः प्रकाशः एव भगवान्। लैट् इति न स्वीकरोतु। अहं बहुवारं वदन्नस्मि, संस्कृतपदानाम् अर्थचिन्तनसन्दर्भे भाषान्तरं कृत्वा
वयं स्वीकुर्मः चेत् यथार्थ अर्थावगमनं न भवति। तत्र प्रकाशः इत्यस्य पदस्य यथार्थार्थः कः? ज्ञानम् इत्यर्थः। उदाहरणत्वेन अहम् उक्तवान्, अस्मान् परितः विद्यमानानि सर्वाणि वस्तूनि तस्य तस्य स्वरूपं यदा प्रकाशयति तत् कथं ते प्रकाशयन्ति? स्वस्य स्वस्य स्वरूपं कथं प्रकाशयन्ति? एक महाप्रकाशः तत्र यदा भवति तदा एव। सूर्यस्य उदयः भवति चेत् प्रातः यदा सूर्योदयः भवति प्रपञ्चे बहूनि वस्तूनि दृश्यमानानि भवन्ति। एतानि सर्वाणि वस्तूनि अत्रैव आसन् खलु? आसन्। किन्तु एकैक वस्तु अपि स्वस्य स्वत्वं किमर्थं प्रकाशयितुं न शक्नोति स्म? महाप्रकाशः तत्र नास्ति इति कारणेन। महाप्रकाशः इति मम प्रयोगः एव, अवगमनार्थम् उक्तवान्। तत्र सूर्यस्य प्रकाशः यदा भवति तत्र सस्यानि, अन्यवस्तूनि, जन्तवः एतत् सर्वमपि स्वं प्रकाशयितुं शक्नोति। भगवान् कः इति भवान् चिन्तयति चेत् भगवान् कः अस्ति? अत्रत्य महाप्रकाशः एव भगवान् अस्ति। तत् कथं वयम् अवगन्तुं शक्नुमः? तत्र विद्यमानानि पश्यतु, महाप्रकाशे एकैकं कार्यमपि सस्यानि सन्ति, स्वं ते तस्मिन् प्रकाशे प्रकाशयितुं शक्नुवन्ति। तस्य आकारः, तस्य स्वभावः, तत्सर्वं तस्मिन् आधारित। तस्मिन् इत्युक्ते तत्र एक वस्तु अस्ति, इदानीं घटी अस्ति इति चिन्तयतु। तद् घटित्वम् इति यदस्ति, अथवा सिंहः अस्ति, सिंहत्वम् इति अस्ति, तद् महाप्रकाशे तस्य आरोपः न करणीयः। तद् सिंहः एव तद् तिष्ठति। किन्तु महाप्रकाशस्य सान्निध्ये एव वयम् एतस्य अनुभवं प्राप्तुं शक्नुमः। महाप्रकाशः नास्ति चेत्, ज्ञानं नास्ति चेत् किमपि वयम् अवगन्तुं न शक्नुमः। किन्तु महाप्रकाशः यदा भवति एतत् सर्वम् अनुभववेद्यं भवति। किन्तु वस्तुषु तस्य एकैकत्रापि किम् अस्ति? तत् महाप्रकाशस्य किमपि कर्तुं शक्नोति वा? न शक्नोति किल? तत्तत् वस्तु तादृशमेव तिष्ठति। तत्र तस्य भिन्न भिन्न कारणानि भवन्ति। तत् एव भगवान् अग्रे अग्रिमश्लोकेषु वदति, किमर्थम् एवमस्ति, एतत् किमर्थम् एवमस्ति। सर्वं भगवान् एव निर्मितवान् किल? सर्वत्र किमर्थम् अत्र न्यूनताः सन्ति, अत्र अन्यत् सर्वम् एतत् कथं प्राप्तम् अस्ति इत्यादि चिन्तनानि यदा मनसि भवन्ति, तस्य स्पष्टीकरणार्थं भगवान् अग्रिमश्लोकस्यापि किं वदामि, उपस्थापनं करोति अस्माकं पुरतः। किञ्चित् तदेव अहम् उक्तवान्, विषयः किञ्चित् गभीरः अस्ति। द्विविध प्रकाशविषये मया अत्र उक्तम्। एकः प्रकाशः कः? इदानीम् अत्र एषा दूरवाणी अस्ति, एषा घटी अस्ति, एतादृशं बहूनि वस्तूनि, एतत् पुस्तकमस्ति, एतत् वस्त्रमस्ति इत्यादि। वस्त्रम् इति एका किं वदामि, एका तस्य स्वभावः, अथवा पुस्तकम् इति। किमर्थम् अहम् एतत् पुस्तकम् इति किमर्थं वदामि? एतत् स्वरूपं पुस्तकस्य
एकतत्त्वम् आविष्कर्तुं योग्य एक वस्तु अस्ति एतत् किल पुस्तकं भवतु वस्त्रं भवतु वस्त्रं वस्त्रत्वं प्रकाशयति पुस्तकं पुस्तकत्वं प्रकाशयति घटी घटीत्वं प्रकाशयति दूरवाणी दूरवाणीत्वं प्रकाशयति अहं दूरवाणी अस्मि इति सः अस्मान् बोधयति तद् रूपम् अथवा तद् वस्तु तस्य गुणाः तस्य उपयोगः एतत् सर्वम् अहं दूरवाणी अस्मि इति प्रकटयति किञ्चित् तस्मिन् विषये अवगतं स्यात् एवमेव इतोपि विशालरीत्या वयं किञ्चित् पश्यामः चेत् मनुष्यः मनुष्यत्वं सिंहः सिंहत्वं व्याघ्रः व्याघ्रत्वं दुष्टः तुष्टत्वं सात्विकः सात्विकत्वं किल उत्तमत्वं तस्य तस्य स्वभावः एकैक वस्तु पृथक् प्रकाशयति तत्रापि एक प्रकाशः अस्ति तत्रापि एकं ज्ञानमस्ति किन्तु महाप्रकाशस्य एतस्य कः भेदः इत्येव भगवान् स्पष्टीकरोति जनाः किं चिन्तयन्ति स्वाभाविकतया अहं वसुदेवपुत्रः कृष्णः इति ते अवगच्छन्ति अर्जुनः कथम् अवगतवान् ओ एषः मम मित्रं कृष्णः इति सः अवगतवान् अस्मासु एकैकः कथम् अवगच्छामः ओ एषः गुरुवायूरप्पन् गुरुवायूर्पुरेशः इति ते चिन्तयन्ति कथं गुरुवायूर्पुरेशः इति चिन्तयन्ति मम गुरुवायूर्पुरेशः अहमेव स्वयं स्वरूपं दत्तवान् तस्य खलु तत्रैव अहं तिष्ठन् अस्मि किन्तु भगवान् वदति सम्यक् एव एतत् सर्वमपि अहमेव किन्तु केवलम् एतद् एव अहं न मम यथार्थस्वरूपम् एतद् नास्ति मम यथार्थस्वरूपं किमस्ति अहम् उदाहरणार्थं वदामि अहम् एषः महाप्रकाशः इति भवन्तः चिन्तयन्तु महाप्रकाशस्य सान्निध्ये एतत् सर्वमपि स्वस्य स्वस्य प्रकाशस्य उत्पादनं कर्तुं शक्नुवन्ति स्वयं व्यक्तित्वं ते सर्वे अपि प्रकटयितुं शक्नुवन्ति साक्षी रूपेण एषः पुरुषः अस्ति इति कारणेन एव स्वस्य अवगमनार्थम् एवं चिन्तयामः मम प्रकोष्ठे अथवा कुत्र अहम् उपविशामि अत्र प्रकाशः अस्ति इति कारणेन एव अहम् अन्यानि वस्तूनि अत्र सन्ति इति अहं पश्यामि वस्तुतया प्रत्येकं वस्तु वयं स्वीकृत्य पश्यामः चेदपि तस्मिन् तस्य सत्त्वं तस्य प्रकाशः अस्ति एव आसने आसनस्य रूपमस्ति आसनस्य उपयोगः अस्ति किल अवगच्छन्ति खलु आसनस्य उपयोगः इत्युक्ते आसनं किमर्थमस्ति आसन्दः अथवा आसनं किमर्थमस्ति तस्य क्रियायाः उपयोगः कुत्र भवति तत्रैव तस्य प्रयोजनमस्ति आसन्दस्य उपयोगः कः उपवेष्टुम् एकम् उपकरणमस्ति एकः तस्मिन् आसन्दे यदा उपविशति तदा एव आसन्दः आसन्दत्वं प्राप्नोति खलु कस्य कृते यः उपविशति तस्य कृते किन्तु सः आसन्दः पूर्वमेव तत्र अस्ति खलु आसन्दत्वम् अपि तत्रैव अस्ति खलु किन्तु क्रियायाम् एव तस्य अनुभूतिः भवति इत्यर्थः इदानीं तृतीय स्टेप् प्रति वयम् आगतवन्तः इतोपि सरलतया अवगन्तुं शक्नुमः घटी अस्ति घटी अथवा छुरिका अस्ति छुरिका किमर्थमस्ति यदा कर्तयति शाकां कर्तयामि अहम् अथवा वस्तूनि अहं कर्तयामि
क्रिया यत्र चलति तत्र एव तस्य प्रवृत्तिः अस्ति, तत्र एव तस्य छुरिकात्वम् अस्ति। किन्तु प्रवृत्तिः न चलति इति चिन्तयतु, तत् वस्तु अस्ति, वयं किमर्थं सा छुरिका अस्ति इति वयं वदामः, वयम् अवगतवन्तः, वयं जानीमः तत्र कर्तनं करोति इति स्वभावः तस्मिन् तद् अस्ति, तद् वस्तु एव तद् प्रकाशयति। अवगतम्? क्रिया अपि नास्ति, क्रिया अपि अस्ति, वस्तु अपि अस्ति, छुरिका अपि अस्ति, किन्तु प्रकाशः नास्ति चेत् वयम् एतद् द्रष्टुम् अनुभोक्तुं न शक्नुमः। अत्र विद्यमान क्रिया अस्ति किल, कर्तनम् इति क्रिया, तत् भगवान् वा अथवा छुरिका इति वस्तु तद् भगवान् वा अथवा एतस्य सर्वस्यापि प्रकाशं करोति, ज्ञानं ददाति, तत्सः प्रकाशः भगवान् वा इत्येव प्रश्नः अस्ति। किन्तु छुरिका कर्तनं करोतु, छुरिकाम् उपयुज्य कर्तनं करोतु न करोतु, कर्म करोतु न करोतु, तेन कारणेन प्रकाशस्य कोऽपि भेदः भवति वा, महाप्रकाशस्य कोऽपि भेदः भवति वा, अथवा एतस्य किमपि उपयोगः नाम इत्यादि कार्याणि महाप्रकाशे कोऽपि भेदं जनयितुं शक्नोति वा? न। महाप्रकाशः छुरिका कर्तनं करोति, छुरिका तत्र अहं छुरिका अस्मि इति बोधयति, एतादृश सन्दर्भेषु प्रकाशः इति यदस्ति तत् सः प्रकाशः अन्यत् किमपि बोधयति वा? प्रकाशः अस्ति वा नास्ति वा? तत्र किमपि नास्ति, किन्तु तस्य सान्निध्ये एव एतस्य कार्यं चलति। एतावान् सम्बन्धः एतेषां मध्ये अस्ति। एतत् कथं वयम् अवगन्तुं शक्नुमः? स्वयम् अस्माभिः एतदर्थमेव आध्यात्मिकविद्यायाः अवगमनं भवेत्, पठनं भवेत् इति वदति। आध्यात्मिकविद्या इत्युक्ते किम्? अन्तरङ्गं प्रति अस्माभिः सञ्चारः करणीयः। वेदान्तदर्शनं वेदानाम् अन्तिमभागः, तदेव किमस्ति? उपनिषत् इति वदति। यथार्थतत्त्वं तस्य अवगमनं भवितव्यं चेत् तदा वयं भगवन्तम् अवगन्तुं शक्नुमः। तत्रैव शुद्धस्वरूपविषये वदति। किं वदति? पुरुषः केवलं तस्य सन्निधि अस्ति इति कारणेन सान्निध्यमात्रेण अन्य सर्वस्यापि प्रकाशनं तत् करोति। कियत् डप्त् अस्ति इति चिन्तयन्तु भवन्तः। तत् किमपि कार्यं न करोति, किन्तु तस्य सान्निध्यं तत्र अस्ति चेदेव अन्य सर्वविध क्रियाकलापाः अत्र सम्भवन्ति। किन्तु एते क्रियाकलापाः तस्मिन् इत्युक्ते ब्रह्मणि अथवा प्रकाशे किमपि चलनम् आनेतुं शक्नोति वा? किमपि आनेतुं न शक्नुवन्ति। प्रकाशः अस्ति इति कारणेन एव, अथवा ज्ञानम् इति अस्ति इति कारणेन एव, अथवा पुरुषः इति अस्ति इति कारणेन एव, अथवा परमात्मा इति अस्ति इति कारणेन एव तस्य सान्निध्यमात्रेण एव एतत् सर्वमपि गोचरं भवति, दृष्टिगोचरं भवति, अनुभवतले आगच्छति। किन्तु तत् किमपि करोति वा? सः प्रकाशः किमपि करोति वा? तत् ज्ञानं किमपि करोति वा? किमपि न करोति। तत् किञ्चित् वयम् अवगच्छामः इति चिन्तयामि। अस्माकं चिन्तनानुसृतम् अस्माकम् अन्तरङ्गे तस्य बोधः भवति।
पदानाम् अर्थावगमनेन पूर्णबोधः न भवति किल पदानाम् अर्थावगमनस्तरतः उपरि भावनायाः स्तरं प्रति गत्वा भावनायाः स्तरतः अनुभवस्य स्तरं प्रति यदा वयं गच्छामः अनुभूतितलं प्रति यदा गच्छामः तदानीं श्लोकस्य अर्थस्य अनुभवः भवति एतदेव संस्कृतपठनस्य वैशिष्ट्यमस्ति एतदेव भगवद्गीतायाः अध्ययनस्य वैशिष्ट्यमस्ति पुनः पुनः पारायणं करोति चेत् पुनः पुनः पठामि चेत् पुनः पुनः चिन्तयामि चेत् तस्मिन्नेव अहं ध्यानं करोमि चेत् तेन सह अहम् एकात्मतां प्राप्नोमि चेत् तस्य अनुभूतिः मयि सम्भवति तस्य नाम एव ज्ञानम् इति वदति स्पष्टमस्ति इति चिन्तयामि अहम् अवगतवान् इति वदति चेत् एतं श्लोकम् अहम् अवगतवान् इति वदति चेत् तस्य कः अर्थः एतस्मिन् श्लोके कः विषयः उक्तः अस्ति सः विषयः मम अनुभवमण्डले प्रकाशितमस्ति इत्यर्थः तावत् गभीरमस्ति तत् मम अनुभवमण्डले तस्य ज्ञानस्य प्रकाशः अधुना अस्ति चेदेव अहं तत् तं श्लोकम् अहम् अवगतवान् इति अहं वक्तुं शक्नोमि अस्मिन् श्लोके भगवान् किं वदति अहं तत्र पुरुषः अस्मि अथवा अहं प्रकाशः अस्मि मम प्रकाश कारणेन मम प्रकाश इति वक्तुं न शक्यते अहमेव प्रकाशः तत्र भगवान् एव प्रकाशः सः प्रकाशः तत् ज्ञानम् अस्ति इति कारणेन एव अन्य सर्वाणि वस्तूनि स्वस्य स्वत्वं तत्र प्रकटयितुं शक्नुवन्ति किन्तु तदेकमेकं स्वत्वम् अहं वा न मम कोऽपि सम्बन्धः तत्र नास्ति भगवान् इत्युक्ते कृष्णः इति भवान् पश्यतु वसुदेवपुत्रः इति पश्यतु अथवा कुरुक्षेत्रे गीतोपदेशं करोति पार्थसारथी इति पश्यतु यत्किमपि भवान् द्रष्टुं शक्नोति यथार्थज्ञानस्य प्रकाशः यदा भवति तदा भवतः अन्तरङ्गे एतस्य स्पष्टीकरणं भवति एवं भवति एतत् सर्वमपि भगवान् अस्ति इति अवगमनं भवति अथवा एतत् सर्वं न साक्षात् भगवान् इत्युक्ते एतस्य सर्वस्यापि कारणस्वरूपं यदस्ति समग्रकार्यस्यापि पृष्ठतः एकं कारणम् अस्ति अस्मिन् प्रपञ्चे न्यायशास्त्रदृष्ट्या कार्यकारणसिद्धान्तदृष्ट्या वयं गच्छामः चेत् कारणस्वरूपमेव भगवान् इति वयम् अवगन्तुं शक्नुमः तदेव अवगमनम् इति पदस्य अर्थः वयम् अग्रिमश्लोकमपि पश्यामः एतेन सह सम्बन्धः अस्ति अग्रिमश्लोकस्यापि इतोपि एतं विषयं किञ्चित् लघूकृत्य किञ्चित् वन स्टेप् अधः आगत्य अस्माकम् अवगमनार्थं विवरणं करोति तत्र पश्यतु अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम् मम परं भावम् अजानन्तः मूढाः मानुषीं तनुम् आश्रितं मां भूतमहेश्वरम् अवजानन्ति वयं सर्वे वयं कथं पश्यामः ओ एषः गोपालः कृष्णः एषः वृन्दावने गोपिकाभिः सह क्रीडां करोति इति कृष्णः एषः मम बन्धु कृष्णः इति अर्जुनः चिन्तयति तादृशं मम परं भावम् अजानन्तः अहं कः इति सम्यक् अवगमनं विना
मूढाः मानुषीं तनुम् आश्रितं मां भूतमहेश्वरम् अवगच्छन्ति। ते मम केवलं मानुषिकरूपं यद् मया स्वीकृतं तदेव अहम् इति ते चिन्तयन्ति। अवगतम् इति चिन्तयामि। तात्पर्यं किं? सर्वेषां भूतानाम् ईश्वरः अहं भक्तेच्छावशात् भक्तानाम् इच्छा कारणेन मनुष्यरूपेण भूमौ अवतीर्णः अस्मि। मम इमं मनुष्याकारं दृष्ट्वा अविवेकिनः अयं साधारणः इति भावयन्तः तिरस्कुर्वन्ति। ते एषः कः? एषः मम बन्धुः अस्ति अथवा एषः तत्कार्यं कृतवान् किल? वयं भागवतं पठामः चेत् अथवा महाभारतं पठामः चेत् वयं भगवान् एकः मनुष्यः इति अस्माकं तले भगवन्तं संस्थाप्य वयं चर्चां कृत्वा विदण्डवादान् कृत्वा कालव्यापनं कुर्मः। रामः सीतायाः त्यागं कृतवान्, तत् सम्यक् वा? कस्मिन् विषये अस्माभिः चिन्तनीयं? रामः रामायणं पठित्वा शम्भुगवधं कृतवान्, तत् सम्यक् वा? बालीनिग्रहणं कृतवान्, एतत् सम्यक् वा? तत् सम्यक् वा? भवान् कः अस्ति एतत् सर्वं चिन्तयितुं? रामायणं किमर्थं लिखितवान् अस्ति? तत्र एकैक उपदेशं स्वीकृत्य पठतु। लक्ष्मणोपदेशसदृश एकैक उपदेशाः सन्ति तत्र। शुद्ध आत्मीयतत्त्वस्य प्रकाशनम् अस्माकं पुरतः स्पष्टीकरोति, तत् न पश्यति। तत्र महाप्रकाशं वयं न अवगच्छामः। एकैक भागं स्वीकृत्य वयं चिन्तयामः चेत् संस्कृते एका कथा अस्ति किल? चत्वारः किं वदामि, चत्वारः अन्धाः मिलित्वा गजं द्रष्टुं गतवन्तः। एकः गत्वा गजस्य पादे स्पर्शं कृतवान्, एकः पुच्छे स्पर्शं कृतवान्, एकः शुण्ड मध्ये स्पर्शं कृतवान्, एकः कर्णे स्पर्शं कृतवान्। कुत्रापि ते स्पर्शं कृत्वा ते आगत्य ते व्याख्यानं कुर्वन्ति। गजः कीदृशः अस्ति? यः पुच्छस्य स्पर्शनं कृतवान् सः वदति मार्जनी इव अस्ति गजः इति वदति। यः पादस्य स्पर्शनं कृतवान् सः वदति स्तम्भः इव अस्ति गजः। एकः यः कर्णस्य स्पर्शं कृतवान् सः वदति शूर्पः इव अस्ति गजः। यः तस्य दन्तः अस्ति किल, दन्तस्य स्पर्शनं कृतवान् सः वदति सूची इव अस्ति गजः इति वदति। वस्तुतः गजः कीदृशः केऽपि न जानन्ति। चत्वारः अपि स्वस्य अनुभवतले समग्रज्ञानं विहाय ते व्याख्यानं कुर्वन्ति। गजः तु एतत् सर्वमपि गजः अस्ति खलु? अस्ति, किन्तु एतदेव मार्जनी वा गजः? स्तम्भः इव वा गजः? अथवा किं शूर्पः इव वा गजः? न, तस्य दर्शनमेव आसीत्। तद् तस्य परिमिति मध्ये स्थित्वा एव सः द्रष्टुं शक्नोति। किन्तु यः समग्रं गजं द्रष्टुं शक्नोति सः अवगच्छति गजः इत्युक्ते एतत् सर्वं न। गजः इत्युक्ते अन्य भिन्न एकस्वरूपम् अस्ति। यदा गजं वयम् अवगच्छामः, गजं वयं यदा पश्यामः, तस्मिन् समये अस्माकम् अन्तरङ्गे विद्यमान अनुभूतिः पार्श्वशः अथवा खण्डशः पश्यामः चेत् भवति वा? विपरीत अनुभूतिः भवति बहुधा। तदेव भगवान् अत्र अस्मान् स्मारयति। मम मानुषीं रूपं दृष्ट्वा ते चिन्तयन्ति एतदेव अहम् इति ते चिन्तयन्ति। वस्तुतया अहम् एतत् किमपि नास्मि इति अन्तरङ्गे तादृशज्ञानं भवेत्। तदर्थम् एव तस्य विवरणम् एतादृशरीत्या कृतम्।
अग्रिमश्लोकमपि पश्यामः। 12 श्लोकः। मोक्षाशा मोक्षकर्माणो मोक्षज्ञाना विचेतसः राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः। यथार्थ तत्त्वस्य विवरणम् 11 श्लोके कृतः। इदानीं वयं संपूर्णतया तस्य अवगमनं कर्तुं न शक्नुमः चेत् कथं तद् अभवत् इति तस्य अधः आगत्य भगवान् पुनः एकेन श्लोकेन अस्मान् बोधयति। मोक्षाशा मोक्षकर्माणो मोक्षज्ञाना विचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रुताः। प्रकृतिं मोहिनीं श्रुताः। पदच्छेदः कः? मोक्षाशा मोक्षकर्माणः मोक्षज्ञानाः विचेतसः राक्षसीं आसुरीं। राक्षसीं आसुरीं पदच्छेदं करोति। राक्षसीं आसुरीं चैव च एव प्रकृतिं मोहिनीं श्रिताः। विद्यमानानि पदानि पश्यन्तु। मोक्षाशा मोक्षकर्माणः मोक्षज्ञानाः विचेतसः राक्षसीं आसुरीं च एव प्रकृतिं मोहिनीं श्रिताः। श्लोकं पठितुं शक्नुवन्ति इति चिन्तयामि। मोक्षाशा मोक्षकर्माणो मोक्षज्ञाना विचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। प्रत्येकं पदस्य अर्थचिन्तनं कुर्मः। मोक्षाशा आशा इत्युक्ते तृष्णा आग्रहः। मोक्षाशा इत्युक्ते व्यर्थ आशा। मोक्ष कर्माणः व्यर्थ कर्माणः व्यर्थ यज्ञाः। आग्रहः अनन्तरं कर्म। कीदृश आग्रहः कीदृश कर्म? मोक्षाशा मोक्षकर्माणः। व्यर्थ तृष्णा व्यर्थ प्रयत्नः व्यर्थ यज्ञाः। मोक्षज्ञान तेन किं भविष्यति? निष्फलज्ञानं भवति। तेन ज्ञानमपि यत् ज्ञानं तेन सम्भवति केन? आशाकारणेन तृष्णाकारणेन तस्य आधारेण क्रियमाण कर्मकारणेन अहम अवगतवान् इति कीदृश ज्ञानं भविष्यति? तत् ज्ञानं निष्फलं भवति। विचेतसः केषां तादृशं भवति? विगतविवेकाः। चेतः तत्र तेषां स्पष्टता न भवति। तत्र एतदेव इति अवगमनं न भवति। तस्य कारणं पुनः वदति। किम् अभवत् इति तत्त्वं वदति। व्यर्थतृष्णाः व्यर्थयज्ञाः निष्फलज्ञानाः विगतविवेकाः। एतत् सर्वं सम्भवन्ति। कारणं किम्? राक्षसीम् आसुरीं राक्षसीम् इत्युक्ते राक्षससम्बन्धिनीम् आसुरीम् असुरसम्बन्धिनीं च एव प्रकृतिं स्वभावं मोहिनीं केन कारणेन एतत् सर्वं भवति? व्यामोहकारिणीं श्रिताः आस्थिताः। कथम् अस्माकम् अनवगमनं भवति अथवा कथं वयं ब्रह्मस्वरूपं सम्यक् न अवगच्छामः इति वदति अत्र। पश्यतु, प्रत्येकं पदं स्वीकृत्य चिन्तयामः चेत् इतोपि अग्रे वयम् अवगन्तुं शक्नुमः।
राक्षसीं राक्षसीम् इत्युक्ते कः अर्थः अथवा आसुरीं द्वयमपि स्वीकरोतु राक्षसीम् आसुरीं राक्षसीम् इत्युक्ते हिंसापूर्णम् अन्येषां दुःखं जनयति हिंसा हिंसापूर्ण कर्म अथवा आसुरीं कर्म आसुरीं कर्म इत्युक्ते किं तत्र कापट्यम् अन्येषां वञ्चना एतत् सर्वं तस्मिन् कर्मणि भवति केन कारणेन भवति तेषां विषये अस्माकं चिन्तनं न भवति वयम् अस्माकं सुखविषये एव चिन्तयामः मम सुखं भवेत् इति विचिन्त्य राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः कियत् स्पष्टतया वदति इति पश्यतु राक्षसीम् आसुरीं चैव प्रकृतिं तस्य आधारेण एव वयं कुर्मः अस्माकं कर्म हिंसापूर्णं भवति अहम् एक कर्म यदा करोमि तद् अन्येषां दुःखस्य कारणं भवति चेत् द्वितीयम् आसुरीं कर्म अस्ति चेत् आसुरीं कर्म इत्युक्ते तत्र कापट्यम् अस्ति चेत् शुद्धता नास्ति चेत् मनःशुद्धिः नास्ति चेत् स्पष्टता नास्ति चेत् कापट्यं तत्र सम्भवति चेत् तादृश कर्म कदापि अस्माकं कृते शान्तिं न ददाति इत्यर्थः अस्माभिः शान्तैः भवितव्यम् इत्युक्ते समाधानेन अस्माभिः भवितव्यं चेत् शान्तिपूर्ण समाधानपूर्ण जीवनं करणीयं चेत् आसुरीं राक्षसीं कर्म अस्माभिः न करणीयम् कियत् स्पष्टतया बोधयति इति पश्यतु भवतः मनः अद्य विचलितमस्ति चेत् केनापि कारणेन अद्य भवान् शान्तः नास्ति चेत् भवान् दुःखम् अनुभवति चेत् तस्य कारणं किम् आसुरीं राक्षसीं कर्म भवान् कृतवान् तावत् स्पष्टतया भगवान् वदति तस्मात् भवता किं चिन्तनीयम् अद्य मया क्रियमाणानि कर्माणि आसुरिक कर्म अस्ति वा राक्षसिक कर्म अस्ति वा इति चिन्तनीयम् तत्र वदति किमर्थम् आसुरिक कर्म भवति किमर्थं राक्षसीय कर्म भवति मम तमोगुण रजोगुण प्रेरित कर्म यदा भवति तद् आसुरीं राक्षसीं कर्म एव भवति तत्र एव अस्माकं स्वभावस्य परिष्कारः अस्माभिः करणीयः अस्माकं प्रकृतिः अद्य राक्षसीं आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः पश्यतु व्यामोहकारिणी अस्ति एषा मोहिनी अस्ति एषा मोहं जनयति किल अहम् एवं करोमि चेत् अहम् एवं सम्पादयामि एवं करोमि चेत् मम एतत् मिलति इत्यादि चिन्तनकारणेन अस्माकम् अन्तरङ्गे किं भवति हिंसापूर्ण कर्म तदेव राक्षसी कर्म इति वदति नाम एव पश्यतु राक्षसिक स्वभावः हिंसा हिंसा कीदृशी हिंसा एतत् सर्वं सविस्तरं भवन्तः चिन्तयितुं शक्नुवन्ति मम कारणेन मम वाक्यकारणेन मम व्यवहारकारणेन मम केनापि मम कारणेन अन्यः एकः दुःखम् अनुभवति चेत्
अन्यस्य कष्टं भवान् ददाति चेत् सः तत् कर्म कीदृशकर्म भवति? राक्षसीयकर्म भवति। तदर्थमेव महाभारतं पश्यतु, रामायणं पश्यतु, अथवा यत्किमपि पुराणं स्वीकृत्य पश्यतु, हिरण्यकशिपु, हिरण्याक्षः, रावणः, एतान् सर्वान् अपि एतदर्थमेव चित्रीकृतमस्ति किल। रामायणे रावणस्य अवतरणं करोति। रावणस्य 10 मस्तकानि सन्ति इति वदति। कः अर्थः? काम, तस्य तादृश काम अस्ति इति चिन्तनं। तस्य टॉप मोस्ट भारतीय चिन्तनानुसृतं पश्यतु, अन्यस्य पत्नी अपि मम भवतु इति यदा सः चिन्तितवान् किल, सीतां दृष्ट्वा तस्य तादृशी चिन्ता यदा जाता, अतिकामात् रावणो नष्टः, तस्य नष्टः तत्रैव सम्भवति। तदेव वदति, राक्षसिकत्वम् अस्मासु यदा भवति तस्मिन् सन्दर्भे राक्षसिकत्वस्य कारणं किं? मोहिनीं, तत्र मोहं जनयति। किं मोहं जनयति? तत्र सर्वमपि मम आवश्यकम् इति काम। भवता मनस्समाधानं प्राप्तव्यं चेत्, मनश्शान्तिः प्राप्तव्या चेत् भवता किं करणीयमस्ति? भवतः अन्तरङ्गे विद्यमान रावणस्य हननं करणीयम्। भवान् अन्यस्य उपरि आरोपणं कृत्वा प्रयत्नं करोति चेत् कदापि भवान् शान्तिं न प्राप्नोति। तस्मात् कुत्र प्रयत्नः करणीयः इति भगवान् वदति। सत्व रज तमो गुणाः सन्ति किल, तत्र तमो गुण रजो गुण प्राधान्य कारणेन अस्माकम् अन्तरङ्गे, अस्माकं कर्मणि, अस्माकं यज्ञः कीदृशः भवति? आसुरीं यज्ञः भवति अथवा राक्षसीं यज्ञः भवति। तस्य कारणं किं? मोहिनीम् अस्ति। मोहकारणेनैव एतत् सम्भवति। तस्मात् प्रकृतिं मोहिनीं श्रिताः, कारणं किं? प्रकृति मोहिनीमेव ते आश्रयं कुर्वन्ति। कारणं यथार्थतत्त्वं ते विस्मृतवन्तः। एतस्य संपूर्ण विश्वस्य जगतः आधारः प्रकृतिं मोहिनीं न, किन्तु वयं तादृशरीत्या भावनां कुर्मः इति कारणेन, चिन्तयामः इति कारणेन, तस्य पृष्ठतः वयं गच्छामः इति कारणेन कदापि वयं यथार्थतत्त्वं न अवगच्छामः। अस्माकम् अन्तरङ्गे आनन्दः अपि न भवति। सर्वदापि किं भवति? राक्षसीम् आसुरीम् एतां प्रकृतिं त्यक्त्वा कथं राक्षसीम् आसुरीं भवति? तमोगुण रजोगुण प्राधान्येन। तमोगुणस्य आधिक्येन अथवा रजोगुणस्य आधिक्येन अस्माकं सर्वविध प्रवृत्तिः कीदृशी प्रवृत्तिः भवति? आसुरी भवति अथवा राक्षसी भवति। तेन अहं शान्तिं प्राप्तुं, समाधानं प्राप्तुं आजीवनम् अहं प्रयत्नं कुर्वन् अस्मि, किन्तु भगवान् वदति भवान् तत् प्राप्तुं न शक्नोति। कारणं भवतः चिन्तनं कथं भवेत्? मोह आधारेण भवान् कार्याणि करोति चेत् भवान् तत् प्राप्तुं न शक्नोति इति बोधे। पुनः पश्यतु, तस्य अन्वयः अस्ति मोखाश मोखकर्मणो मोखज्ञानाविचेतसः राक्षसीम् आसुरीं च मोहिनीं प्रकृतिम् एव श्रिताः, तदेव आश्रिताः इत्यर्थः। सामान्य अर्थः कः? येषां मनोरथः व्यर्थः, कर्म व्यर्थम् इत्युक्ते मनोरथः इत्युक्ते किं? तेषां चिन्तनानि प्रयोजनशून्यानि,
कर्म तेषां प्रवृत्ति अपि प्रयोजनशून्यानि तेषां ज्ञानम् अहं तत् जानामि एतत् जानामि एतत् सर्वम् अवगतवान् इति चिन्तयति किल तादृशज्ञानं च व्यर्थं तादृशबुद्धिहीनाः ते कथं तत्र पतिताः तमोगुणप्रधानाः राक्षसानां प्रकृतिमाश्रिताः जनाः मनुष्याकारं माम् अवलोक्य अयं साधारणः इति भावयन्तः अवमानयन्ति इत्युक्ते अवमानयन्ति इत्युक्ते तं न अवगच्छन्ति इत्यर्थः तावदेव भगवन्तं ते न अवगच्छन्ति कियत् अगाधतया भगवान् एतत् अत्र तत्त्वं निवेशितवान् अस्ति इत्युक्ते उपविश्य एतस्य श्लोकस्य साधना करणीया अस्माभिः तदा एव तस्य अवबोधः अस्माकं भवति अस्माकं त्रिगुणात्मक प्रकृतिकारणेन अस्माकं चिन्तनं स्वभावः प्रवृत्तिः तत्सर्वं मोहकारणेन राक्षसी भवति अथवा आसुरी भवति तत् कथं भवति मोहकारणेन मोहकार्यस्य कारणं किं तमोगुण रजोगुणप्रधान चिन्तनकारणेन केन कारणेन तमोगुणं भवति केन कारणेन रजोगुणं भवति भगवान् अत्र उक्तवान् नास्ति अग्रे वदेत् किल अस्माकं भोजनम् इत्युक्ते किं किं भवान् आहरति किं किं भवान् स्वीकरोति तत् सर्वं भवति प्रतिफलति तस्य कारणानि वयम् अग्रिमश्लोकेषु पश्यामः अद्य वयम् अत्र उपसंहरामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शान्ति शान्ति शान्तिः धन्यवादः महोदय धन्यवादः सर्वेषां नमस्कारः धन्यवादः महोदय अर्थम् अवगच्छन्ति वा धन्यवादः महोदय धन्यवादः अर्थम् अवगच्छन्ति